आदरणीय प्रधानाचार्य महोदय, पूज्य गुर्व मम प्रयास पाठना च सर्वेभ्यः मम नमः। अहं गणतन्त्र दिवसस्य विषये किञ्चित् वक्तुमिच्छामि। अस्मिन् दिवसे 26 जनवरी 1915 अस्माकं भारतदेशस्य संविधानं प्रवृत्तम् अभवत्, यस्मिन् भारतम् एकं प्रजासत्तात्मकं गणराज्यम् अभवत्। गणतन्त्र दिवसः अस्मान् भारतस्य स्वतन्त्रतायै प्राणान् उत्सृष्टवतां वीराणां शहीदानां बलिदानं स्मरति। अस्मिन् दिने भारतीयसेनायाः, वायुसेनायाः, नौसेनायाः च भव्य परेड् भवति, यत्र अस्माकं राष्ट्रस्य शक्तिम् एकतां च पश्यामः। संविधानम् अस्माकं देशस्य मार्गदर्शनं करोति। सर्वे नागरिकाः समानं महत्त्वं धारयन्ति। वयं सर्वे भारतस्य प्रजाः एव प्रशासनं कुर्वन्ति इति सिद्धान्तस्य पालनं कुर्मः। एतत् पर्व अस्मान् राष्ट्रस्य प्रति कर्तव्यं स्मरति। अन्ते अहं सर्वान् छात्रान् वदामि, वयं सर्वे मिलित्वा सत्येन, अहिंसया, देशभक्त्या च भारतदेशं महान् करिष्यामः। आगच्छन्तु, वयं प्रतिज्ञां कुर्मः, वयम् उत्तमाः नागरिकाः भविष्यामः। अस्माकं भारतं सदैव समृद्धं, शक्तिशालीं च भवतु इति मम कामना। जयतु संस्कृतं, जयतु संविधानं, जयतु भारतम्। जय हिंद, जय भारत। एक बार जोरदार तालियां हो जाए इस प्रतिभाशाली छात्रा के लिए।